शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः। गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। न्यासः। अस्य श्री ललिता सहस्रनाम स्तोत्रमाला मन्त्रस्य वाशिन्यादि वाग्देवता ऋषयः अनुष्टुप् छन्दः श्री ललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटेति बीजं मध्यकूटेति शक्तिः श्री शक्तिकूटेति कीलकम्। श्री ललिता महात्रिपुर सुंदरी प्रसाद सिद्धि द्वारा चिंतित फला वातर्यर्थे पठे पाठे विनियोगः। ध्यानम् सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापि न वक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पल पलं बिभ्रतिं सौम्यां रत्नघटस्थ रक्तचरणां ध्यायेत् परामम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं घृतपाशां कुशपुष्पबाणचापां अनिमादिभिरावृता मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभामपीतवस्त्रां करकलितलसद्देम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततं भयदां भक्तनम्ना नम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुम विलेपना मलिकचुम्बी कस्तूरिकां समन्दहसितेक्षणां सशरचाप पाशां अशेष जनमोहिनी अरुणमाल्यभूषाम्बरां जपा कुसुम भासुरां जप विधौ स्मरेदम्बिकाम्। ओम श्री माता श्री महाराज्ञी श्रीमत् सिंहासनेश्वरी चिदग्निकुंड संभूता देव कार्य समुद्यता उद्यद्भानु सहस्राभा चतुर्बाहु समन्विता राग स्वरूप पाषाढ्या क्रोधाकारांकुशोज्ज्वला मनोरूपेक्षुको दंडा पंचतन्मात्र सायका निजारुण प्रभापूर मज्जत ब्रह्मांड मंडला चंपकाशोक पुन्नाग सौगंधिक कलसत्कचा कुरुबिंदमणि श्रेणी कनत कोटीरमंडिता अष्टमी चंद्र विभ्राज दलिक स्थल शोभिता मुखचंद्र कलंकाभा मृगनाभि विशेषका वदन स्मर मांगल्य गृह तोरण चिल्लिका वक्त्र लक्ष्मी परिवाह चलन मीनाभलोचना नव चंपक पुष्पाभा नासा दंड विराजिता ताराकांति तिरस्कारी नासाभरण भासुरा कदम्ब मंजरी क्लुप्त कर्णपूर मनोहरा ताटंक युगलीभूता तपनोडुपमंडला पद्मराग शिलादर्श परिभावी कपोलभुः नव विद्रुम बिंबश्री नयकारी रदनच्छदा शुद्ध विद्यांकुरांकार द्विज पंकित द्योज्वला कर्पूर बीटिका मोद समकर्ष दिगंतरा। तेजसल्लापमाधुर्यमिरिद्भत्सितकच्छपि मन्दस्मितप्रभापूरमच्युत्कामेशमानसा अनाकलितसादृश्यसुच्चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यस्तोत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ता फलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमालिलता फलकुचद्वयी। लक्षयोमलताधारता समुन्नीय मध्यमा स्तनभारतलन्मध्य पट्टबन्धत्वलित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यऋषणासामभूषिता कामेशज्ञात सौभाग्यमार्दवोरुत्वयान्विता माणिक्यमुकुटाकारसानुद्वयविराजिता इन्द्रकोपपरिक्षिप्तस्मरतोणाभमज्जङ्घिका गूढगुल्फा कूर्मपृष्ठजयिष्णुप्रपदान्विता नखदैत्य सञ्छन्न नमिज्जनतमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा विज्ञानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मरालीमन्दगमना महालावण्यशा सेवतिः। सर्वाभरण नगत्याङ्गी सर्वाभरणभूषिता शिवकामेशराङ्गस्थ शिवस्वाभिनवल्लभा सुमेरुमत्य शृङ्गस्थ श्रीमन्नगरनायिका चिन्तामणिकृतान्तस्थ पञ्चब्रह्मस्दिघा महापद्माडवि समस्त कदम्बवनवासिनी सुधासारक मध्यस्थ कामाक्षि कामदायिनी देवर्षिगण संगाद स्तूयमानत्व वैभवा पण्डासुरयुक्त शक्ति सेन समन्विता संपत्करी समारूढ़ सिंदूर व्रजसेविता अश्वारूढ़ दीक्षिसात्व कोटि कोड्वीरा श्रावुदा चक्रराज रथारूढ़ सर्वायुध परिष्कृता केय चक्र रथारूढ़ मंत्रिणी परिसेविता गिरिचक्र रथारूढ़ तण्डानाद पुरस्कृता ज्वालामालिनी काक्षिप्त भगिनी प्राहार मध्यः पण्डोसन युक्त शक्ति विक्रम अर्षिता नित्या पराक्रमाडोप निरीक्षण समुत्सुका पंडपुत्र वद युक्त पाला विक्रम नंदिता मंत्रिण्यम्म विरसित विषंग वददोषिता विसुक्र प्राणहरण वारागी वीर्य नंदिता मागे कामेश्वर मुखालोक कल्पित श्री गणेश्वर। महागणेश निर्भिन्न विघ्न यंत्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यश्रवर्षिणी करांगुली नगोत्पन्न नारायण दशाकृतिः महापाशुपदास्त्राग्नि निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्ध सबण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादिदेव समुस्तुत वैभव हर नेत्राग्नि संदग्ध काम संजीवनौषधिः श्रीमद्वाग्भव कूडैक स्वरूप मुख पंकजा खण्डाद कडि पर्यन्त मध्य कूड स्वरूपिणी शक्ति कूडैक तापन्न कट्य धोभागधारिणी मूल मंत्रात्मिका मूल कूडत्रयत् कलेबरा कुलामृतैक रसिका कुल संगेत पालिनी कुलांगना कुलांगस्था कौलिनी कुलयोगिनी अगुला समयांतस्था समयाचार तत्परा मूलाधारैक निलया ब्रह्म ग्रंथि विभेदिनी मणिपूरांधर्तिता विष्णु ग्रंथि विभेदिनी आज्ञा चक्रांधरालस्था रुद्र ग्रंथि विभेदिनी सहस्राम्बुजारूढ़ा सुधासाराभिवर्षिणी तडिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्ति कुंडलिनी बिसदन्तुदनीयसी। भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्ति भक्त सौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मधायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपब्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा निष्कलङ्गा निरुपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोपा लोभनाशिनी निस्संशया संशयज्ञी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिक्कुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचार समनी दोषवर्जिता सर्वज्ञा सान्द्र करुणा समानादिगवर्जिता सर्वशक्तिमयी सर्वमङ्गला सत्कतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्र रुब्बा मनोन्मणि मागेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापादकनाशिनी महामाया महासत्वा महाशक्तिर्महारदिकी महाभोगमैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्र महामन्त्र महायन्त्र महासना महायाः क्रमाराध्या महाभैरव पूजिता महेश्वर महाकल्प महातांडव साक्षिणी महाकामेश महिषी महात्रिपुर सुंदरी सदुषष्टि युवशाराढ्या सदुषष्टि कलामयी महासदुषष्टि कोटि योगिनी गणसेविता मनुविद्या चंद्र विद्या चंद्र मंडल मध्यका सारु रूपा सारु कासा चारु चंद्र कलाधरा सरासर जगन्नाथ सक्र निकेतना पार्वती पद्मनयना पद्मराग समप्रभा। पंचप्रेतासनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञान घनरूपिणी ध्यान ध्यात्र ध्येय रूपा धर्मा धर्म विवर्जिता विश्वरूपा जागरणी स्वपंती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविंद रूपिणी संहारिणी रुद्ररूपा तिरोधान करीश्वरी सदाशिवानुग्रहदा पंचकृत्य परायणा भानुमंडल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः सहस्रशीर्ष वदना सहस्राक्षी सहस्रपात् आब्रह्म कीट जननी वर्णाश्रम विधायिनी निजाज्ञा रूप निगमा पुण्या पुण्य फलप्रदा श्रुति सीमंत सिंदूरी कृतपादाब्जधूलिका सकलागम संदोह शक्ति संपुट मौक्तिका पुरुषार्थ प्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिका नादि निधना हरि ब्रह्मेन्द्र सेविता नारायणी नाद रूपा नाम रूप विवर्जिता ह्रींकारी ह्रीमती हृत्या हेयोपादेय वर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणीरस्य रणत्किङ्किनी मेखला रमा राकेन्तु वदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसग्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगदीकन्ता करुणा रससागरा कलावती कलालाभा कान्ता कादम्बरीप्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञपालिनी क्षयवृत्ति विनिर्मुक्ता क्षेत्रबाला समर्चिता विजया विमला वन्द्या वन्दा रोजनवत्सला वाक्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाश विमोचनी समश्रुता शेष पाषण्डा सदाचार प्रवर्तिका तापत्रयाग्निसन्तप्त समाह्लादनसन्त्रिका तरुणी तापसाराध्या धनुमध्या तमोपः सिरिसत्पद लक्ष्यार्थ चितेकरस्वरूपिणी स्वात्मानन्तलविभूत ब्रह्माध्यानन्त सन्ततिः। परा प्रत्यक्षिते रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जयज्जालान्ध्रस्थिता कोड्यान्नपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रगस्तर्पणतर्पिता सत्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षड्गुण्यपरिपूरिता। नित्यक्लिन्ना निर्पमा निर्वाण सुखदायिनी नित्या षोडशिका रूपा श्रीघण्टार्थशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाक्लाद कौमुदी भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः शिवदूदी शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिच्चक्तिचेतना रूपा जडशक्ति जडात्मिका गायत्री व्याहृति सन्ध्या द्विजवृन्द निषेविता तत्वासना तत्त्वमयी पञ्चकोश कोशान्तरस्थिता निस्सीम महिमा नित्य यौवनामदशालिनी मदकूनिर रक्ताशी मदपाडलकण्डभूः चन्दन द्रवदिक्ताङ्गी चाम्बेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी कुलकुण्डालया कौलमार्ग तत्परसेविता कुमारगणनादाम्बा दुष्टि पुष्टिर्मदित्रिदिगी सान्धी स्वधिमधि कान्ति नन्दिनी विघ्ननाशिनी तेजोवदी त्रिनयना लोलाशि कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी सुभ्रु शोभना सुरनायिका कालकण्डी कान्तिमती शोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवत्सा विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विषुक्ति चक्र निलया रक्तवर्णा त्रिलोचना खट्वाङ्गदी प्रहरणा वदनैक समन्विता पायसान्न प्रिया वक्ता वसुलोक भयङ्करी अमृतादि महाशक्ति समृद्धा डाकिनीश्वरी अनाहतब्ज निलया श्यामाभा वदनद्वयां तमशोज्ज्वला क्षमालादि धरा रुधिर संसिता कालयात्यादि शक्तियोग वृदा स्निग्धोदन प्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी। मणिपूराब्ज निलया वदनैत्रय संयुधा वज्राधिका युधोभेदा टामर्यादि पिरावृता रत्नवर्णा मांसनिष्ठा कुडा न प्रीतमानसा समस्त भक्त सुखदा लाहिन्यम्बा स्वरूपिणी स्वादिष्टनाम्बुजगदा सदुर्वक्त्र मनोहरा शूलात्यायुध संपन्ना पीतवर्णादिकर्विदा मेधोनिष्ठा मधुप्रीता बन्दिन्यादि समन्विता तत्तन्यासक्तकृतया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवस्त्रास्ति संस्थिता अङ्कुशादि प्रकरणा वरदादि निषेविता मुक्त उद्दन सप्तसिता सागिन्यम्बा स्वरूपिणी आज्ञा चक्राब्ज निलया शुक्लवर्ण षडानना मच्चा संस्था कंसवदी मुख्य शक्ति समन्विता हरिद्राणैक रसिका कागिनी रूपधारिणी सहस्रतल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ल संस्थिता सर्वतोमुखी सर्वौदन प्रीतचित्ता यागिन्यम्बा स्वरूपिणी स्वाहा स्वदा मतिर्मेधा श्रुति स्मृति अनुत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यस्मरण कीर्तना पुलोमचार्चिता पन्द मोचनी पन्दुरालका विमर्चरूपिणी विद्या व्यदादि जगत्प्रसूः सर्वव्याधि प्रशमनी सर्वमृत्यु निवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तिनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादि वासना लभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसा मत्ता मातृका वर्णरूपिणी महाकैलास निलया मृणाल मृददोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करी भूतकमला कोटिसेविता शिरस्थिता चन्द्रनिभा बालस्तेन्द्रधनुःप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुर्मूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतस्था दहराकाशरूपिणी। प्रतिपन्मुख्य राकान्त तिथिमण्डल पूजिता कलात्मिका कलानाथा काव्यलाप विनोदिनी सचमार रमावाणी सव्य दक्षिण सेविता। आदिशक्तिरमेयात्मा परमा भावना कृतिः अनेक कोटि ब्रह्मांड जननी दिव्य विग्रह क्लींकारी केवला गुह्या कैवल्य पततायिनी त्रिपुराज त्रिमूर्ति त्रितेश्वरी त्र्यक्षरी दिव्य कंदाट्या सिंदूर तिलकांचिता उमा शैलेन्द्र तनया गौरी गंधर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञान विग्रहा सर्ववेदान्त संवेद्या सत्यानंद स्वरूपिणी लोभा मुद्रार्चिता लीला क्लुप्त ब्रह्मांड मंडला अदृश्या दृश्य रहिता विज्ञात्री वेद्यवर्जिता योगिनी योगता योग्या योगानंदा युगंधरा इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदशत्रुबधारिणी अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैदाद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैकस्वरूपिणी बृहदी ब्राह्मणी ब्राह्मी ब्रह्मानंदा बलिप्रिया आशारूपा बृहत्सेना भावा भाव विवर्जिता सुवाराध्या सुभगरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठ निषेवित निजार्चिता। राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी साम्राज्यजायिनी सत्य संधा सागर मेखला दीक्षिता दैत्य शमनी सर्वलोकवशंकरी सर्वा तदा त्रिसावित्री सच्चिदानंद रूपिणी देशकाल परिच्छन्ना सर्वमोहिनी सरस्वती शास्त्रमयी गुहांबा गुह्य रूपिणी सर्वोपधि विनिर्मुक्ता सदा शिवपतिव्रता संप्रदायेश्वरी साध्वी गुरुमंडल रूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणांबा गुह्यकाराध्या कोमलांगी गुरुप्रिया स्वातंत्रा सर्वतंत्रेशी दक्षिणामूर्त रूपिणी सनकादि समाराध्या शिवज्ञान प्रदायिनी चित्कलानंद कलिका प्रेम रूपा प्रियंकरी नाम पारायण प्रीता नंदी विद्या नटेश्वरी मिथ्या जगदिष्ठाना मुक्तिदा मुक्तिरूपिणी लासप्रिया लयकरी लज्जा रंभादिवंदिता भवदा वसुधा वृष्टिः पापारण्य दवानिला दवानला दौर्भाग्यतूल वातूला जराद्वांतर विप्रभा भाग्याब्धि चंद्रिका भक्त चित्त केकी घना घना रोग पर्वत दाम्बोलिर मृत्युदार दारु कुटारिका। महेश्वरी महाकाली महाग्राशा महासना अपर्णा चंडिका चंडमुंडासुरनिषूदनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यंबका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पा निभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलया मंदार कुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्ड भैरवाराध्या मंत्रिणी न्यस्तराज्यदूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्या ज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी कलानदि काव्यकला रसज्ञा रससेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्धामा परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्र विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्जिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चशक्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगज्ञी भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धामा वैभवावर्णरूपिणी जन्म मृत्युजरातप्त ज्ञान विश्रान्तिदायिनी सर्वोपनिषदुद्दुष्टा शान्त्यतीतकलात्मिका गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा कार्यकारण निर्मुक्ता कामकेलितरङ्गिता कनकताटङ्का लीला विग्रहधारिणी अजाक्ष्य विनिर्मुक्ता मुक्ता क्षिप्रप्रसादिनी अन्तर्मुख समाराध्य बहिर्मुख सुदुर्लभा त्रयी त्रिवर्ग निलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधा स्तुतिः संसार पङ्क निर्मग्न सुभद्रन पंडिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धनध्यान विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनि निलया कूटस्थाकुलरूपिणी वीरगोष्ठिप्रिया वीर नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी सामगान सौम्या सदा शिवकुटुम्बिनी सव्यपसव्य मार्गस्था सर्वपत्निवारिणी स्वस्था स्वपा मधुरा तीरा तीर समर्चिता सैधन्याख्य समाराध्य सैधन्य कुसुमप्रिया सदोतिदा सदातुष्टा तरुणदित्यपाटला दक्षिणा दक्षिणारात्या तरस्मेरुकाम्बुजा कौलिनी केवल नर्क्य कैवल्य पददायिनी स्वस्त्रप्रिया सुधिमதி श्रुति संस्कृत वैभव मनस्विनी मणावधि महेशी मंगलाकृति विश्वमाता जगदात्री विशालक्षि विरागिनी प्रकल्पा परमाधारा परामोद मणमणि व्योमकेशी मानसा वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंच प्रेदा मंजारी सायिनी पंचमी पंचभूतेशी पंच सौख्योपचारिणी शाश्वती शाश्वतर्या सर्वदा शंभुमोहिनी तरा तरा सुधा धन्या धर्मिणी धर्मवर्तिनी लोकाधीता गुणाधीता सर्वाधीता समात्मिका पंदूग कुसुम प्रख्या पाला लीला विनोदिनी सुमंगली सोगरी श्रेष्ठाट्य स्वासिनी स्वासी अर्चన प्रीदना शोभना सुत्तमानसा बिंदु दर्पण संदुष्ट पूर्वजा त्रिपुरांबिका दशमुद्रा समाराध्या त्रिपुरा शिवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्ठेशी त्रिकुणम्बा त्रिकोणः अनकाद्भुतचारित्र्या वाञ्छितार्थप्रदायिनी अभ्यासातिचयज्ञाता षडत्वातीतरूपिणी अव्याजकरुणामूर्तिरञ्जानध्वान्तदीपिका आपालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीशक्रराजनिलया त्रिमत्त्रिपुरसुन्दरी श्री शिवा शिवशक्त्यैकरूपिणी ललिताम्बिका एवं श्री ललिता देव्या नाम्नां सागस्रकं जगुगु इति श्री ब्रह्मांड पुराणे उत्तराखण्डे श्री हयग्रीवागस्त्य संवाते श्री ललिता सहस्रनाम कथनं सम्पूर्णम्। यदक्षरपदपृष्ठं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणी नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदाक्षराणि च न्यूनानि चातिरिक्तानि समस्व परमेश्वरी। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जगदीश्वरी। ललिता नवरत्नमाले। ज्ञान गणेशा चरणं चरणं ज्ञान स्कंदा चरणं चरणं ज्ञान सद्गुरु चरणं चरणं ஞானானந்தா சரணம் சரணம். ஆக்கும் தொழிலை தரநாற்றநலம் பூக்கும் நகையாள் புவனேஸ்வரி பால் சேர்க்கும் நவரத்தின மாலையினை காக்கும் கணநாயக வாரணமே. மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே. கற்றும் தெளியார் காடே கதியாய் கண்மூடி நெடுங்கனவான தவம் பெற்றும் தெரியான் இணையன் நிலவம் பெருகும் பிழையேன் பேச தகுமோ. பற்றும் வயிற படைவாழ் வயிற பகைவர் கமனாக எடுத்தவளே வற்றாத அருட்சுனையே வருவாய். மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே. மூல கணலே சரணம் சரணம், முடியா முதலே சரணம் சரணம், கோல கிளியே சரணம் சரணம், குன்றாத ஒளி குவையே சரணம். நீல திருமேனியிலே நினைவாய் நினைவேற்றெளியே நின்றேன் அருள்வாய், வாலை குமரி வருவாய் வருவாய். மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே. முத்தே வருமுத்தொழிலாற்றிடவே முன்னின்றருளும் முதல்வி சரணம், வித்தே விளைவே சரணம் சரணம், வேதாந்த நிவாசினியே சரணம். தத்தேறிய நான் தனையன் தாய்னி சாகாத வரம் தரவே வருவாய், மத்தேருதரி கிணை வாழ்வுடையேன். மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே. அந்தி மயங்கிய வானவிதானம் அன்னை நடம் செய்யும் ஆனந்த மேடை, சிந்தை நிறம் பவளம் பொழிபாரோர் தேம்பொழிலாமிது செய்தவளாரோ. எந்த இடத்தும் மனத்தும் இருப்பாள் எண்ணுபவர் கருள் எண்ணமுகுத்தாள், மந்திர வேதமய பொருளானாள். மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே. காண கிடையா கதியானவளே, கருத கிடையா கலையானவளே, பூண கிடையா பொலிவானவளே, புனைய கிடையா புதுமைத்தவளே. நாணி திருநாமமும் நின் துதியும் நவிலாதவரை நாடாதவளே, மாணிக்க ஒளி கதிரே வருவாய். மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே. மரகத வடிவே சரணம் சரணம், மதுரித பதமே சரணம் சரணம், சுரபதி பணிய திகழ்வாய் சரணம், ஸ்ருதி ஜதிலயமே இசையே சரணம். அரஹர சிவ என்றடியவர் குழும அவரருள் பெற அருளமுதே சரணம், வரணவநிதியே சரணம் சரணம். மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே, மாதா ஜெய ஓம் லலிதாம்பிகையே. பூமேவிய நான் புரியும் செயல்கள் பொன்றா பயனும் குன்றா வரமும், தீமேலிடினும் ஜெயசக்தி என திடமாயடியேன் மொழியும் திறமும், கோமேதகமே குளிர்வானிலவே குழல்வாய் மொழியே வருவாய் தருவாய் மாமேருவிலே வளர்கோகிலமே மாதா ஜெய ஓம் லலிதாம்பிகையே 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 ரஞ்சனி நந்தனி அங்கனி பதும ராகவிஹாசவியாபினி அம்பா சஞ்சல ரோக நிவாரணி வாணி சாம்பவி சந்திரகலாதரி ராணி அஞ்சனமேனி அலங்கிருத பூரணி அமிர்த சுரூபிணி நித்ய கல்யாணி மஞ்சுளமேரு சுந்தனி வாசினி மாதா ஜெய ஓம் லலிதாம்பிகையே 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 வலையொத்த வினை கலையொத்த மனம் மருள பறையாரொளியொத்தவிதா நிலையச்செழியே முடிய தகுமோ நிகழம் துகளாக வரம் தருவாய் அலையற்ற சிவற்றனுபூதி பெறும் அடியார் முடிவாழ் வைடூரியமே மலையத்துவசன் மகளே வருவாய் மாதா ஜெய ஓம் லலிதாம்பிகையே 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 எவரத்தினமும் இசைவாய் லலிதா நவரத்தின மாலை நபின்றிடுவார் அவர் அற்புத சக்தி எல்லாம் அடைவார் சிவரத்தினமாய் திகழ்வார் அவரே மாதா ஜெய ஓம் லலிதாம்பிகையே மாதா ஜெய ஓம் லலிதாம்பிகையே மாதா ஜெய ஓம் லலிதாம்பிகையே மாதா ஜெய ஓம் லலிதாம்பிகையே. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ।